हरि ओम्। नमः सर्वेभ्यः। अद्य अष्टादशमी कक्षार्थं सर्वेभ्यः स्वागतम्। Welcome you all for the 18th session on online Sanskrit classes. अद्यतनपाठात् पूर्वम् एकवारं वयं पूर्वतनकक्षायाः पुनस्मरणं कुर्मः। अत्र गतकक्षायाः पुनस्मरणम् अस्ति। गतकक्षायां चेत् नो चेत् इति दृष्टवन्तः। इत्युक्ते आङ्ग्लभाषया इफ् नाट् इति वक्तुं शक्नुमः। उदाहरणं वृष्टिः अस्ति चेत् कार्यालयं न गच्छामि, नो चेत् गच्छामि। ज्वरः अस्ति चेत् पूजा अस्ति चेत् देवालयं गच्छामि, नो चेत् वाटिकां गच्छामि। सो एवं बहूनि उदाहरणानि वयं दृष्टवन्तः गतकक्षायां। तथैव अग्रिमविषयः अतः वृष्टिः अस्ति, अतः विलम्बः अभवत्। श्वः पूजा अस्ति, अतः देवालयं गमिष्यामि। श्वः मम मित्रम् आगच्छति, अतः मित्रेण सह वाटिकां गच्छामि। सो अतः एवं आङ्ग्लभाषया सो इति वक्तुं शक्नुमः। अनन्तरम् अग्रिमविषयः यतः इति आङ्ग्लभाषया बिकास् इति वक्तुं शक्नुमः। वृष्टिः अस्ति, अतः कार्यालयं न गच्छामि। कार्यालयं न गच्छामि यतः वृष्टिः अस्ति। पूजा अस्ति, अतः देवालयं गच्छामि। देवालयं गच्छामि यतः पूजा अस्ति। तथैव मम मित्रं श्वः आगमिष्यति, अतः मित्रेण सह वाटिकां गमिष्यामि। अहं मित्रेण सह वाटिकां गमिष्यामि यतः मम मित्रं श्वः आगमिष्यति। एवं बहूनि उदाहरणानि वयं दृष्टवन्तः। अनन्तरं यद्यपि तथापि, यद्यपि ज्वरः अस्ति तथापि अहं कार्यालयं गच्छामि। यद्यपि वृष्टिः अस्ति तथापि अहं छत्रं न नयामि। सो एवं यद्यपि तथापि एतस्य प्रयोगः भवति। अनन्तरम् एते विषयाः 71 पुटसङ्ख्यातः 74 पुटसङ्ख्यापर्यन्तम् एते विषयाः सन्ति इति वयं दृष्टवन्तः। अद्यतनविषयः अस्ति यः, सः, या, सा, यत्, तत्। सो वयं पूर्वमेव वयं जानीमः सः, सा, तत् एते शब्दाः सर्वनामशब्दाः सामान्यतया पुल्लिङ्ग, स्त्रीलिङ्ग, नपुंसकलिङ्गे एतेषां प्रयोगः भवति। सः बालकः, सा बालिका, तत् पुस्तकं, तत् व्यजनं, सा द्विचक्रिका, सः देवालयः। सो एवम् उदाहरणानि वयं दृष्टवन्तः। वी हव् सीन् एक्साम्पल्स् लैक् दम्। सो इदानीम् अन्यत्रयः शब्दाः सन्ति, यथा यः, या, यत् इति। So there are 3 more new words in this slide. So वयम् उदाहरणं दृष्ट्वा वयं जानीमः। उदाहरणम् एकमस्ति अत्र, यः तत्र गच्छति सः मम मित्रम्। यः तत्र गच्छति सः मम मित्रं, सः मम मित्रं, he is my friend. यः तत्र गच्छति, the one who is going there, he is my friend. यः तत्र गच्छति सः मम मित्रं, the one who is going there is my friend. तथैव अग्रिम उदाहरणमस्ति, यः वेदिकायां भाषणं करोति सः मम पिता। सः मम पिता, he is my father. यः वेदिकायां भाषणं करोति, one who gives a speech in the stage, he is my father. So basically you are relating 2 sentences using yaha and saha. And tathaiva strilinge api samanam eva. Ya gayati sa mama mata. Sa mama mata, she is my mother. And ya gayati, the one who sings, he is my mother. Ya gayati sa mama mata.
अनन्तरं या द्विचक्रिका तत्र अस्ति सा मम द्विचक्रिका, सा मम द्विचक्रिका, दट् इस् मै टू व्हीलर्. या द्विचक्रिका तत्र अस्ति सा मम द्विचक्रिका, द टू व्हीलर, the one which is there, the two wheeler which is there, that is mine. So and अग्रिम उदाहरणं तथैव यत् तत्, यत् अहं वदामि तत् सत्यं, तत् सत्यं, that is true. यत् अहं वदामि तत् सत्यं, the one which I say is true. And यत् पुस्तकं मम पिता पठति तत् पुस्तकम् अहं पठितवान्, तत् पुस्तकम् अहं पठितवान्, I read that book. यत् पुस्तकं मम पिता पठति, I read the book which my father is reading now. So that's the meaning. So अत्र कोऽपि प्रश्नः अस्ति चेत् प्रष्टुं शक्नुवन्ति. अनन्तरम् अयं विषयः सामान्यविषयः एव. यदि वयं भाषणं कुर्मः, सम्भाषणं कुर्मः, तस्मिन् समये एतेषां प्रयोगः सामान्यतया दृश्यते. यः, या, यत्, एतेषां प्रयोगः. अत्र कोऽपि प्रश्नः अस्ति चेत् प्रष्टुं शक्नुवन्ति. अत्र अद्यतन नूतनविषयः कोऽपि नास्ति, एषः एव अद्यतननूतनविषयः अस्ति. अद्यतनकक्षा अस्ति, अभ्यासकक्षा इति अहम् उक्तवान्. अतः वयं किञ्चित् अभ्यासमपि वयं कुर्मः. So as I said earlier, it is a practice session. So let us try to do some practice for today. अत्र किम् अस्ति, अभ्यासकक्षायाम् अभ्यासविषयः एकः दीयते. एकम् अभ्यासविषयम् अहं ददामि. तस्मिन् विषये वयं किञ्चित् चर्चां, किञ्चित् सम्भाषणं वयं कुर्मः. अनन्तरम् अत्र नियमः कः इत्युक्ते, so here in this practice session I will be giving some topic or few topics. Let us talk over those topics. And अत्र नियमः कः इत्युक्ते, एषा चर्चा, या चर्चा अत्र भवति अभ्यासकक्षायां, सा चर्चा यूट्यूब् मध्ये न लभ्यते. अहं यूट्यूब् मध्ये न स्थापयामि. सो अतः यत्किमपि भवन्तः वक्तुम् इच्छन्ति चेदपि वक्तुं शक्नुवन्ति. So whatever discussion is going to happen after this, so will not be part of YouTube session. Only the lessons will be part of the YouTube session, and all the other discussions will not be part of the session. So you are free to make any sentences, you are free to discuss anything. So that I will assure on that. And अद्यतन विषयः अस्ति, प्रत्येकैकः अपि भवतः नाम किम् इति वदामः. अनन्तरं भवतः नगरं किं, कुतः भवान् अस्ति, भवती अस्ति. अनन्तरं भवन्तः अद्य किं किं कृतवन्तः. So what all things you did today, just for you don't need to share everything, so you can just frame sentences to match this question. अद्य अग्रिमविषयः अपि अस्ति, सुभाषितम्. एकं सुभाषितं वक्तुम् इच्छामि. अत्र सुभाषितमस्ति, काकः कृष्णः, पिकः कृष्णः, को भेदः काकपिकयोः, वसन्तकालसम्प्राप्ते काकः काकः, पिकः पिकः. अत्र अस्य सुभाषितस्य अर्थः अस्ति, काकस्य वर्णः कृष्णः, पिकस्य वर्णः कृष्णः. सो दर्शने समानमेव दृश्यन्ते, परन्तु एतयोः भेदः कः? What is the difference between kaka and pika? Pika is a cuckoo. So what is the difference between the crow and the cuckoo? Vasantakala samprapte, when the Vasanta Rutu comes, that is when we can identify which is kaka and which is pika. So Vasantakala samprapte, kakaha kakaha, pikaha pikaha iti subhashitam. तथैव अग्रिम सुभाषितमपि अस्ति, हंसः श्वेतः, बकः श्वेतः, को भेदो हंसबकयोः. So hamsa, the swan is also white, and crane is also white. What is the difference between them? Neera kshire viveke, hamso hamsaha, bako bakaha. So when it comes to the knowledge of
differentiating the water and milk, that is when we can identify which is Hamsa and which is Baka. So that's what the Subhashitam says. So the meaning of this would be, whenever the right time comes, the skills of particular people comes out. So that's a tatparyam for this Subhashitam. धन्यवादः. अद्यतन कक्षायाः संक्षेपः अस्ति यः सः या सा यत् तत्. अनन्तरम् अभ्यासविषये वयं काञ्चित् चर्चां कृतवन्तः. तथैव सुभाषितद्वयं वयं दृष्टवन्तः. इदानीम् अभ्यासपुस्तके एषः विषयः 370 पुटसङ्ख्यायाम् अस्ति. इदानीम् अद्यतनकक्षायाः समाप्तिः भवति. अस्तु, धन्यवादः. वयम् अग्रिमकक्षायां वयं सर्वे मिलामः. Thanks for attending the session. Let us all meet again in the next session. Thank you.